ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुवे सर्वलोकानां विशदे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वदादिदच्चार्तेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तगुहगं सत्यं परं धीमहि। धर्मप्रोजितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषिभिस्तत्क्षणम्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरघोरसिगा भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेति तन्मयदया तरवोऽभिनेदु तं सर्वभूतं हृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतिथि तमोन्तं संसारिणां करुणयागपुराणगुह्यं तं व्याससुवनमुपयामि गुरुं मुनीनाम्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदः कुन्वन्ति दिव्यैस्तवैः वेद्यैताङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थितकथ्यतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरदो मम। भूतिर्महद्वीर्य इमा पुरो विभु निर्माय सेदे यतमूषु पूरुषः मुक्ते गुणां षोडश षोडशात्मक सोऽलं कृषिष्ट भगवान् वदांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ तृतीयोऽध्यायः। उद्धव उवाच। ततः स आगत्य पुरं सुभित्रो चिकीर्षयासं बलदेव संयुधः निपाततुङ्गाद्रिपुरोधनाथं हतं व्यकर्षत् व्यसुनोजसोऽभ्याम्। सान्दीपने सकृदत् प्रोक्तं ब्रह्मादीत्य सविस्तरं तस्मै प्राधाद्वरं पुत्रं मृदं पञ्चजनोदरात्। समाहृदा भीष्मककन्यया ये श्रियः सवर्णेन बुभूषयैषां गान्धर्ववृत्त्यामिषदां स्वभागं चक्रे पदं मूर्धनि ददः सुपर्णः। कगुत्मदो विधनसोदमित्वा स्वयंवरे नाग्नजितीमुवाह तद्भग्नमानानपि गृध्यदोऽज्ञान् जग्ने क्षदः शस्त्रभृदः स्वशस्त्रैः। प्रियं प्रभुर्ग्राम इव प्रियाय विदुर्सुरर्चद्युदरं यदर्थे वज्राद्रवत्तं सगणोरुशान्तः क्रीडामृगो नूनमयं वधूनाम्। सुदं मृदेकं वपुषाग्रसन्दं दृष्ट्वा सुनाभोन्मदिदं धरित्र्या आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तपुरमाविवेश। तत्रावृदास्तामरदेव कन्या परिमार्थबन्धुम् उत्थाय सद्यो जगृहुः प्रकर्ष क्रीडानुराग प्रहृदावलोकैः। आसा मुहूर्त एकस्मिन् नानागारेषु योषितां सविधं जगृहे पाणीन् अनुरूपस्वमायया। तासपत्यानजनयदात्मतुल्यानि सर्वदः एकैकस्यां दश दश प्रकृतिर्विभूषया। कालमागद्दशाल्वादीननिकैरुन्दधपुरम् अजीखनत् स्वयं दिव्यं स्वपुंसां तेज आदिशत्। शम्बरं द्विविधं बाणं मुरं बल्वलमेव च प्रीतादयत्। अददे भातृपुत्राणां पक्षयोपतितान् नृपान् चचाल भूकुरुक्षेत्रं येषामापततां बलैः। सकर्णदुःशासन सौबलानां कुमन्त्रपाकेन हतश्रियायुजं सुयोधनं सानुचरं शयानं भग्नोरुमुर्व्यामनन्दपश्यन्। कियान् भुवोऽयं शपितोरुभारो यद्रोण भीष्मार्जुन भीममूलैः अष्टादशाक्षौहिणिको मदंशै आस्ते बलं दुर्विशकं यदूनाम्। मितो यदैचां बभिदा विवादो अध्वामदादाम्रविलोचनानां नैषां वधोपाय इयानतोऽन्यो वैरुध्यते अन्तर्ददते स्वयं स्म। एवं सञ्चिन्त्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्म दर्शयन्। उत्तरायां धृतः पुरो वंशस्वाद्वभिमन्युना स वै द्रौण्यस्त्र छंसिन्न पुनर्भगवता धृतः। अयाजयद्धर्मसुतम् अश्वमेधैस्त्रिभिर्विभुः सोऽवीक्ष्मामनुजैरक्षन् रेमे कृष्णमनुव्रतः। भगवानपि विश्वात्मा लोकवेदपदानुगः कामांसि सेवे द्वारवत्यामसक्तः साङ्ख्यमास्थितः। स्निग्धस्मितावलोकेन वाजापीयूषकल्पया चरित्रेणानवद्येन श्रीनिकेतेन चात्मना। इमं लोकममुं चैव रमयन् सुधरां यदून् ते क्षणदया दत्त क्षणस्त्री क्षणसौहृदः। तस्यैवं रममाणस्य संवत्सरणगान् बहून् गृहमेधेषु योगेषु विरागः समजायत। दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विस्रम्भेद योगेन योगेश्वरमनुव्रतः। पुर्यां कदाचित् क्रीडद्भिर्यद्दुभोजः कुमारगैः कोपिदामून् मुनयक्षेपुर्भगवन्मदकोविदाः। ततः कतिपयैर्मासैः वृष्णिभोजान्तकादयः ययुप्रभासं संहृष्टा यदर्देव विमोहिताः। तत्र स्नात्वा पितॄन् देवान् ऋषिश्चैव तदम्भसा तर्पयित्वा विप्रेभ्यो गावो बहुगुणा ददुः। हिरण्यं रजतं शय्यां वासांस्यज्जिनकम्बलान् यानं रदानिभान् कन्या धरां वृत्तिकरीमपि। अन्नं चोरुरसं तेभ्यो दत्त्वा भवदर्पणं गोविप्रार्था सव शूराः प्रणेमुर्भुवि मूर्धभिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे तृतीयोऽध्यायः। सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द।